नमो नमः। मम नाम सन्तोषः सन्नम्नवरः। अहं धारवाडजिल्लातः कर्नाटकराज्यतः अस्मि। इदानीं भवतां सम्मुखे किञ्चित् विषयं चर्चां कुर्वन्नर्थम् अहम् उपस्थितः अस्मि। इदानीं छात्राः भवतां सम्मुखे अहं किञ्चित् अभिनयं कृत्वा दर्शयामि। भवन्तः अहं किम् अभिनयं करोमि इति वक्तव्यम्। अस्तु, प्रारम्भं कुर्मः। ध्यानेन पश्यन्तु। पश्यतु। किम् अहं भोजनं करोमि। अहं जलं पिबामि। अहं शृणोमि। अहं पश्यामि। अहं हसामि। ओ, दृष्टवन्तः सर्वे? अस्तु, एतत् किं भवति? एतत् क्रिया भवति। आङ्ग्लभाषायां वदति वर्ब् इति। अस्तु, प्रतिदिनं वयम् एव कुर्मः, अस्ति न वा? प्रतिदिनं भोजनं करोमि, जलं पिबामि, शृणोमि। किं शृणोति? इदानीम् अहं वदामि, भवन्तः शृण्वन्ति। यदा भवन्तः वदन्ति तदा अहं शृणोमि। एतत् कृते किं भवति? एतत् क्रियापदानि भवन्ति, अनन्तरं क्रिया अपि वदति। अनन्तरं संस्कृते व्याकरणे किं भवति? व्याकरणे किञ्चित् विषये कृते कारक इति वदन्ति। किम् इति वदन्ति? कारक इति वदन्ति। कारक अर्थात् क्रियापदस्य सम्बन्धः कर्ता सहेन भवति, तदेव कारकः भवति। यदा अहं खादामि इत्युक्ते अहमेव खादामि। किम्? अहं कः खादति? अहं खादामि, शिक्षकः खादति। अनन्तरं तत्र कोऽपि बालकः अस्ति चेत् कः खादति? बालकः खादति। अनन्तरं बालिका शृणोति चेत् का शृणोति? बालिका शृणोति। एतदर्थम् अत्र षट्कारकाः भवन्ति। ते कारकाणि कानि इति वयं पश्यामः। पश्यतु, अत्र षट्कारकः इति लिखितमस्ति। कर्ता, कर्म, करण, संप्रदान, अपादान, अधिकरण। अत्र षट् कारकाणि भवन्ति। किति? एतद् भवति पञ्च, अनन्तरम् एकं भवति षट् कारकाणि भवन्ति। परन्तु अत्र सम्बन्धः किमर्थं न आगतं? सम्बन्धं केवलम् अत्र सम्बन्धः एव भवति। अत्र कर्ता न भवति, क्रिया न भवति। अतः तत् सम्बन्धं कारकमध्ये न स्वीकृतं, तत् विभक्तिमध्ये स्वीकृतं भवति। अत्र वयम् प्रथमेव अहं भवतां कृते दर्शितवान्। किम्? अहं खादामि। कर्ता, अहं कर्ता अस्मि, खादामि क्रियापदः भवति। अतः प्रथम किं भवति? कारकः कर्ता भवति। अद्य वयं किं पठितवन्तः? केवल कर्ता कारकं पठितवन्तः। अहं वदामि, भवन्तः शृण्वन्ति। भवन्तः शृण्वन्ति, अहं वदामि। अहं वदामि, अध्यापकः वदति, छात्रः शृणोति, छात्राः शृण्वन्ति। एतदेव वयम् अद्य अधीतवन्तः। अग्रिम कर्म कारकं वयं श्वः पश्यामः। धन्यवादः।